प्रजापतीनां पतये नमो नमः विश्ववेदाय धावते सर्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणं सुजमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुकाविभ्यो जिगागुंसभ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्रञ्चरभ्यप्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यम्बेभ्यश्च वो नमो नमः उताभ्यश्च कुम्भतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो जन्मकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपद्मे च व्युत्तरेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो वेदुष्टमाय शेषुमते च नमो अश्वाय च वामनाय च नमो पुरते च वरिषीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आश्वे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्ध्वाय चावस्वन्याय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्ते च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च सत्याय च नमः काट्याय च देव्याय च नमः श्रोत्याय च सरस्याय च नमो नाद्याय च वैशन्धाय च नमः गोप्याय च भक्त्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युद्ध्याय च नमः ईत्र्याय च धव्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वराय च दूरेवताय च नमो हन्त्रे च हनीयसे च नमो वृक्षे मोद्वेष्टितं भोजं मे ददामि यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतान् यो रुद्रो अग्नौ यो अप्सुयोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टुभि यस्विषुः सुधन्वायो विश्वस्य क्षयदिवेशजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो मसुरन्दुवस्य
अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजो योगुनिवाहिमर्शनः सहस्रमयुतं पाशामृत्यो मत्यायहं तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां क्रन्दरसि रुद्रो मा विशान् अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे भूता च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे शिवौ च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे द्यौ च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अपुंसश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च महुपांसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म अर्ग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौत्रश्च मे पाद्रीवतश्च मे हार्योजनश्च मे युध्नश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्पर्वश्च महुपनवाश्च मे दिशवणे च मे ध्रुवकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्नेत्रं च मे अभिर्धानं च मे गुहाश्च मे सदश्च मे पुरोडाशाश्च मे पतिजाश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे सुरमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी रङ्गलयोदिशश्च मे यज्ञेन कल्पन्तामुश्च मे सामश्च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे रात्रयो दृश्यावृतान्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयश्च मे त्रिवी च मे दित्यवाश्च मे दित्यौली च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवा च मे तुल्यौली च मे वैष्णवा च मे वैष्णौली च ममुक्षा च मे वजा च मघवश्च मे वेहश्च मे नग्वां च मे धेनुश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम भानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाज मे तिस्रश्च मे